ओम गंगणपतये नमः। आज आप महागणपति महामंत्र श्रवण करने वाले हैं। गणेश भगवान विघ्न विनाशक देव माने जाते हैं और गणेश भगवान का स्मरण मात्र हमारे जीवन से समस्त प्रकार के संकटों का नाश कर देता है। महागणपति महामंत्र श्रवण करने मात्र से शत्रुओं की बुद्धि विकृत हो जाती है। कोई भी शत्रु हमें नुकसान पहुंचाने के बारे में विचार करना भी बंद कर देता है। इस मंत्र के प्रभाव से समस्त प्रकार की ग्रह बाधा शांत होती है। नकारात्मक ऊर्जाओं का वास हमारे शरीर से और घर से समाप्त हो जाता है। दारिद्रता का नाश होता है और ग्रह बाधाएं शांत होती हैं। महागणपति महामंत्र एक प्रकार से कहा जाए कि यह एक प्रकार का अस्त्र मंत्र है। इस मंत्र का सही विधि विधान से जापन करने पर, सही विधि विधान से पाठन करने पर समस्त प्रकार के शत्रुओं का नाश हो जाता है। चलिए भगवान गणेश का ध्यान करते हुए महागणपति महामंत्र श्रवण करते हैं और प्रार्थना करते हैं कि हमारे जीवन से समस्त प्रकार के शत्रु, रोग, ग्रह दोष और नकारात्मक ऊर्जा, खासकर दारिद्रता दूर हो जाए। ऐसी प्रार्थना करते हुए इस महामंत्र को श्रवण करते हैं और गणेश भगवान की कृपा प्राप्त करते हैं। सुनते रहिए। नमो महागणपतये पीतवर्णाय दक्षिणशुण्डयुक्ताय वामाङ्गे शक्तिसहिताय अर्धचन्द्रमुकुटधारणाय दशभुजाय मम जनमाङ्गे स्थितदेवग्रह योनिग्रह योगनिग्रह दैत्यग्रह दानव बरसन ग्रह राक्षस ग्रह ब्रह्म राक्षस ग्रह सिद्ध ग्रह यक्ष कुरु ग्रह विद्याधर ग्रह किन्नर ग्रह गंधर्व ग्रह अप्सरा ग्रह भूत ग्रह पिशाच ग्रह कुसमांड ग्रह गजादि ग्रह पूतना ग्रह बाल ग्रह सूर्यादि नव ग्रह मुदगल ग्रह पितृ ग्रह बेताल ग्रह शत्रु ग्रह राजय ग्रह चौर वैरि ग्रह नेत्री ग्रह देवता ग्रह आदि ग्रह व्याधि ग्रह अपस्मरादि ग्रह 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 पुर ग्रह उरग ग्रह सरज ग्रह उक्त ग्रह डामर ग्रह उदक ग्रह अग्नि ग्रह आकाश ग्रह भू ग्रह वायु ग्रह शाली ग्रह धान्यादि ग्रह विषय ग्रह ग्रहानाति ग्रह घोर ग्रह छाया ग्रह सर्प ग्रह विष जीव ग्रह वृश्चिक ग्रह काल ग्रह शाल्य ग्रहादि सर्वान् ग्रहान् नाशय नाशय कालाग्निरुद्र स्वरूपेण दह दह अनुनय अनुनय शोषय शोषय मुखय मुखय कंपय कंपय भक्षय भक्षय निमीलय निमीलय मरदय मरदय विद्रावय विद्रावय निधन निधन स्तंभय स्तंभय उच्चाटय उच्चाटय उष्टन्धय उष्टन्धय मारय मारय चंड चंड प्रचंड प्रचंड क्रोध क्रोध ज्वल ज्वल प्रज्वल प्रज्वल ज्वालादित्य बदरे उग्रग्रस उग्रग्रस विजिम्भय विजिम्भय घोषय घोषय मारय मारय हन हन गां गीं गूं गैं गौं गः हुं फट् स्वाहा। ॐ श्रीं ह्रीं क्लीं ऐं श्रीं ग्लौं गं गणपतये वरवरद सर्वजनन्मे वसमानय ठः ठः। ॐ गं गणपतये नमः। ॐ नमो महागणपतये पीतवर्णाय दक्षिणशुण्डयुक्ताय वामाङ्गे शक्तिसहिताय अर्धचन्द्रमुकुटधारणाय दशभुजाय मम जनमाङ्गे स्थितदेवग्रह योनिग्रह योगनिग्रह दैत्यग्रह दानव बरसन ग्रह राक्षस ग्रह ब्रह्म राक्षस ग्रह सिद्ध ग्रह यक्ष कुरु ग्रह विद्याधर ग्रह किन्नर ग्रह गंधर्व ग्रह अप्सरा ग्रह भूत ग्रह पिशाच ग्रह कूष्मांड ग्रह गजादि ग्रह पूतना ग्रह बाल ग्रह सूर्यादि नव ग्रह मुदगल ग्रह पितृग्रह बेताल ग्रह शत्रु ग्रह राजय ग्रह चौर वैरि ग्रह नेत्री ग्रह देवता ग्रह आदि ग्रह व्याधि ग्रह अपस्मरादि ग्रह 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 पुर ग्रह उरग ग्रह सरज ग्रह उक्त ग्रह डामर ग्रह उदक ग्रह अग्नि ग्रह आकाश ग्रह भूग्रह वायु ग्रह शालि ग्रह धान्यादि ग्रह विषय ग्रह ग्रहणादि ग्रह घोर ग्रह छाया ग्रह सर्प ग्रह विष जीव ग्रह वृश्चिक ग्रह काल ग्रह शाल ग्रहादि सर्वान् ग्रहान् नाशय नाशय कालाग्निरुद्र स्वरूपेण दह दह अनुनय अनुनय शोषय शोषय मुखय मुखय कंपय कंपय भक्षय भक्षय निमीलय निमीलय मरदय मरदय विद्रावय विद्रावय निधन निधन स्तंभय स्तंभय उच्चाटय उच्चाटय उष्टन्धय उष्टन्धय मारय मारय चंड चंड प्रचंड प्रचंड क्रोध क्रोध ज्वल ज्वल प्रज्वल प्रज्वल ज्वालादित्य बदने उग्रग्रस उग्रग्रस विजृंभय विजृंभय घोषय घोषय मारय मारय हन हन गां गीं गूं गैं गौं गः ॐ फट् स्वाहा। ॐ श्रीं ह्रीं क्लीं ऐं श्रीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वसमानाय ठः ठः। ॐ। गङ्गणपतये नमः। नमो महागणपतये पीतवर्णाय दक्षिणशुण्डयुक्ताय वामाङ्गे शक्तिसहिताय अर्धचन्द्रमुकुटधारणाय दशभुजाय मम जनमाङ्गे स्थितदेवग्रह योनिग्रह योगनिग्रह दैत्यग्रह दानव बरसन ग्रह राक्षस ग्रह ब्रह्म राक्षस ग्रह सिद्ध ग्रह यक्ष कुरु ग्रह विद्याधर ग्रह किन्नर ग्रह गंधर्व ग्रह अप्सरा ग्रह भूत ग्रह पिशाच ग्रह कुसमांड ग्रह गजादि ग्रह पूतना ग्रह बाल ग्रह सूर्यादि नव ग्रह मुदगल ग्रह पितृ ग्रह बेताल ग्रह शत्रु ग्रह राजय ग्रह चौर वैरि ग्रह नेत्री ग्रह देवता ग्रह आदि ग्रह व्याधि ग्रह अपस्मरादि ग्रह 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 पुर ग्रह उरग ग्रह सरज ग्रह उक्त ग्रह डामर ग्रह उदक ग्रह अग्नि ग्रह आकाश ग्रह भू ग्रह वायु ग्रह शाली ग्रह धान्यादि ग्रह विषय ग्रह ग्रहानाति ग्रह घोर ग्रह छाया ग्रह सर्प ग्रह विष जीव ग्रह वृश्चिक ग्रह काल ग्रह शाल्य ग्रहादि सर्वान् ग्रहान् नाशय नाशय कालाग्निरुद्र स्वरूपेण दह दह अनुनय अनुनय शोषय शोषय मुखय मुखय कंपय कंपय भक्षय भक्षय निमीलय निमीलय मरदय मरदय विद्रावय विद्रावय निधन निधन स्तंभय स्तंभय उच्चाटय उच्चाटय उष्टन्धय उष्टन्धय मारय मारय चंड चंड प्रचंड प्रचंड क्रोध क्रोध ज्वल ज्वल प्रज्वल प्रज्वल ज्वालादित्य बदरे उग्रग्रस उग्रग्रस विजिम्भय विजिम्भय घोषय घोषय मारय मारय हन हन गां गीं गूं गैं गौं गः हुं फट् स्वाहा। ॐ श्रीं ह्रीं क्लीं ऐं श्रीं ग्लौं गङ्गणपतये वरवरद सर्वजनन्मे वसमानय ठः ठः। ॐ गङ्गणपतये नमः। ॐ नमो महागणपतये पीतवर्णाय दक्षिणशुण्डयुक्ताय वामाङ्गे शक्तिसहिताय अर्धचन्द्रमुकुटधारणाय दशभुजाय मम जनमाङ्गे स्थितदेवग्रह योनिग्रह योगनिग्रह दैत्यग्रह दानव बरसन ग्रह राक्षस ग्रह ब्रह्म राक्षस ग्रह सिद्ध ग्रह यक्ष कुरु ग्रह विद्याधर ग्रह किन्नर ग्रह गंधर्व ग्रह अप्सरा ग्रह भूत ग्रह पिशाच ग्रह कूष्मांड ग्रह गजादि ग्रह भूतना ग्रह बाल ग्रह सूर्यादि नव ग्रह मुदगल ग्रह पितृग्रह बेताल ग्रह शत्रु ग्रह राजय ग्रह चौर वैरि ग्रह नेत्री ग्रह देवता ग्रह आदि ग्रह व्याधि ग्रह अपस्मरादि ग्रह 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 पुर ग्रह उरग ग्रह सरज ग्रह उक्त ग्रह डामर ग्रह उदक ग्रह अग्नि ग्रह आकाश ग्रह भूग्रह वायु ग्रह शारि ग्रह धान्यादि ग्रह विषय ग्रह ग्रहणादि ग्रह घोर ग्रह छाया ग्रह सर्प ग्रह विष जीव ग्रह वृश्चिक ग्रह काल ग्रह शाल ग्रहादि सर्वान् ग्रहान् नाशय नाशय कालाग्निरुद्र स्वरूपेण दह दह अनुनय अनुनय शोषय शोषय मुखय मुखय कंपय कंपय भक्षय भक्षय निमीलय निमीलय मरदय मरदय विद्रावय विद्रावय निधन निधन स्तंभय स्तंभय उच्चाटय उच्चाटय उष्टन्धय उष्टन्धय मारय मारय चंड चंड प्रचंड प्रचंड क्रोध क्रोध ज्वल ज्वल प्रज्वल प्रज्वल ज्वालादित्य बदने उग्रग्रस उग्रग्रस विजृंभय विजृंभय घोषय घोषय मारय मारय हन हन गां गीं गूं गैं गौं गः ॐ फट् स्वाहा। ॐ श्रीं ह्रीं क्लीं ऐं श्रीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वसमानाय ठः ठः। ॐ गं गणपतये नमः। नमो महागणपतये पीतवर्णाय दक्षिणशुण्डयुक्ताय वामाङ्गे शक्तिसहिताय अर्धचन्द्रमुकुटधारणाय दशभुजाय मम जनमाङ्गे स्थितदेवग्रह योनिग्रह योगनिग्रह दैत्यग्रह दानव बरसन ग्रह राक्षस ग्रह ब्रह्म राक्षस ग्रह सिद्ध ग्रह यक्ष कुरु ग्रह विद्याधर ग्रह किन्नर ग्रह गंधर्व ग्रह अप्सरा ग्रह भूत ग्रह पिशाच ग्रह कुसमांड ग्रह गजादि ग्रह पूतना ग्रह बाल ग्रह सूर्यादि नव ग्रह मुदगल ग्रह पितृ ग्रह बेताल ग्रह शत्रु ग्रह राजय ग्रह चौर वैरि ग्रह नेत्री ग्रह देवता ग्रह आदि ग्रह व्याधि ग्रह अपस्मरादि ग्रह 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 पुर ग्रह उरग ग्रह सरज ग्रह। मुक्त ग्रह डामर ग्रह उदक ग्रह अग्नि ग्रह आकाश ग्रह भूग्रह वायु ग्रह शाली ग्रह धान्यादि ग्रह विषय ग्रह ग्रहानाति ग्रह घोर ग्रह छाया ग्रह सर्प ग्रह विष जीव ग्रह वृश्चिक ग्रह काल ग्रह शाल्य ग्रहादि सर्वान् ग्रहान् नाशय नाशय कालाग्निरुद्र स्वरूपेण दह दह अनुनय अनुनय शोषय शोषय मुखय मुखय कंपय कंपय भक्षय भक्षय निमीलय निमीलय मरदय मरदय विद्रावय विद्रावय निधन निधन स्तंभय स्तंभय उच्चाटय उच्चाटय उष्टन्धय उष्टन्धय मारय मारय चंड चंड प्रचंड प्रचंड क्रोध क्रोध ज्वल ज्वल प्रज्वल प्रज्वल ज्वालादित्य बदरे उग्रग्रस उग्रग्रस विजिम्भय विजिम्भय घोषय घोषय मारय मारय हन हन गां गीं गूं गैं गौं गः हुं फट् स्वाहा। ॐ श्रीं ह्रीं क्लीं ऐं श्रीं ग्लौं गङ्गणपतये वरवरद सर्वजनन्मे वसमानय ठः ठः। ॐ गङ्गणपतये नमः। ॐ नमो महागणपतये पीतवर्णाय दक्षिणशुण्डयुक्ताय वामाङ्गे शक्तिसहिताय अर्धचन्द्रमुकुटधारणाय दशभुजाय मम जनमाङ्गे स्थितदेवग्रह योनिग्रह योगनिग्रह दैत्यग्रह दानव बरसण ग्रह राक्षस ग्रह ब्रह्म राक्षस ग्रह सिद्ध ग्रह यक्ष कुरु ग्रह विद्याधर ग्रह किन्नर ग्रह गंधर्व ग्रह अप्सरा ग्रह भूत ग्रह पिशाच ग्रह कूष्मांड ग्रह गजादि ग्रह भूतना ग्रह बाल ग्रह सूर्यादि नव ग्रह मुदगल ग्रह पितृग्रह वेताल ग्रह शत्रु ग्रह राजय ग्रह चौर बैरी ग्रह नेत्री ग्रह देवता ग्रह आदि ग्रह व्याधि ग्रह अपस्मरादि ग्रह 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 पुर ग्रह उरग ग्रह सरज ग्रह गुप्त ग्रह डामर ग्रह उदक ग्रह अग्नि ग्रह आकाश ग्रह भूग्रह वायु ग्रह शारि ग्रह धान्यादि ग्रह विषय ग्रह ग्रहणादि ग्रह घोर ग्रह छाया ग्रह सर्प ग्रह विष जीव ग्रह वृश्चिक ग्रह काल ग्रह शाल ग्रहादि सर्वान् ग्रहान् नाशय नाशय कालाग्निरुद्र स्वरूपेण दह दह अनुनय अनुनय शोषय शोषय मुखय मुखय कंपय कंपय भक्षय भक्षय निमीलय निमीलय मरदय मरदय विद्रावय विद्रावय निधन निधन स्तंभय स्तंभय उच्चाटय उच्चाटय उष्टन्धय उष्टन्धय मारय मारय चंड चंड प्रचंड प्रचंड क्रोध क्रोध ज्वल ज्वल प्रज्वल प्रज्वल ज्वालादित्य बदने उग्रग्रस उग्रग्रस विजृंभय विजृंभय घोषय घोषय मारय मारय हन हन गां गीं गूं गैं गौं गः ॐ फट् स्वाहा। ॐ श्रीं ह्रीं क्लीं ऐं श्रीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वसमानाय ठः ठः। ॐ गं गणपतये नमः। नमो महागणपतये पीतवर्णाय दक्षिणशुण्डयुक्ताय वामाङ्गे शक्तिसहिताय अर्धचन्द्रमुकुटधारणाय दशभुजाय मम जनमाङ्गे स्थितदेवग्रह योनिग्रह योगनिग्रह दैत्यग्रह दानव बरसन ग्रह राक्षस ग्रह ब्रह्म राक्षस ग्रह सिद्ध ग्रह यक्ष कुरु ग्रह विद्याधर ग्रह किन्नर ग्रह गंधर्व ग्रह अप्सरा ग्रह भूत ग्रह पिशाच ग्रह कुष्मांड ग्रह गजादि ग्रह पूतना ग्रह बाल ग्रह सूर्यादि नव ग्रह मुदगल ग्रह पितृ ग्रह वेताल ग्रह शत्रु ग्रह राजय ग्रह चौर वैरि ग्रह नेत्री ग्रह देवता ग्रह आदि ग्रह व्याधि ग्रह अपस्मरादि ग्रह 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 पुर ग्रह उरग ग्रह सरज ग्रह उक्त ग्रह डामर ग्रह उदक ग्रह अग्नि ग्रह आकाश ग्रह भूग्रह वायु ग्रह शाली ग्रह धान्यादि ग्रह विषय ग्रह ग्रहानाति ग्रह घोर ग्रह छाया ग्रह सर्प ग्रह विष जीव ग्रह वृश्चिक ग्रह काल ग्रह शाल्य ग्रहादि सर्वान् ग्रहान् नाशय नाशय कालाग्निरुद्र स्वरूपेण दह दह अनुनय अनुनय शोषय शोषय मुखय मुखय कंपय कंपय भक्षय भक्षय निमीलय निमीलय मरदय मरदय विद्रावय विद्रावय निधन निधन स्तंभय स्तंभय उच्चाटय उच्चाटय उष्टन्धय उष्टन्धय। गन्धय मारय मारय चण्ड चण्ड प्रचण्ड प्रचण्ड क्रोध क्रोध ज्वल ज्वल प्रज्वल प्रज्वल ज्वालादित्य बदरे उग्रग्रस उग्रग्रस विजिम्भय विजिम्भय घोषय घोषय मारय मारय हन हन गां गीं गूं गैं गौं गः हुं फट् स्वाहा। ॐ श्रीं ह्रीं क्लीं ऐं श्रीं ग्लौं गङ्गणपतये वरवरद सर्वजनन्मे वसमानय ठः ठः। ॐ गङ्गणपतये नमः। ॐ नमो महागणपतये पीतवर्णाय दक्षिणशुण्डयुक्ताय वामाङ्गे शक्तिसहिताय अर्धचन्द्रमुकुटधारणाय रसभुजाय मम जनमाङ्गे स्थितदेवग्रह योनिग्रह योगनिग्रह दैत्यग्रह दानव बरसण ग्रह राक्षस ग्रह ब्रह्म राक्षस ग्रह सिद्ध ग्रह यक्ष कुरु ग्रह विद्याधर ग्रह किन्नर ग्रह गंधर्व ग्रह अप्सरा ग्रह भूत ग्रह पिशाच ग्रह कूष्मांड ग्रह गजादि ग्रह भूतना ग्रह बाल ग्रह सूर्यादि नव ग्रह मुदगल ग्रह पितृग्रह वेताल ग्रह शत्रु ग्रह राजय ग्रह चौर बैरी ग्रह नेत्री ग्रह देवता ग्रह आदि ग्रह व्याधि ग्रह अपस्मरादि ग्रह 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 पुर ग्रह उरग ग्रह सरज ग्रह गुप्त ग्रह डामर ग्रह उदक ग्रह अग्नि ग्रह आकाश ग्रह भूग्रह वायु ग्रह शालिग्रह धान्यादि ग्रह विषय ग्रह ग्रहणादि ग्रह घोर ग्रह छाया ग्रह सर्प ग्रह विष जीव ग्रह वृश्चिक ग्रह काल ग्रह शाल ग्रहादि सर्वान् ग्रहान् नाशय नाशय कालाग्नि रुद्र स्वरूपेण दह दह अनुनय अनुनय शोषय शोषय मुखय मुखय कंपय कंपय भक्षय भक्षय निमीलय निमीलय मरदय मरदय विद्रावय विद्रावय निधन निधन स्तंभय स्तंभय उच्चाटय उच्चाटय उष्टन्धय उष्टन्धय मारय मारय चण्ड चण्ड प्रचण्ड प्रचण्ड क्रोध क्रोध ज्वल ज्वल प्रज्वल प्रज्वल ज्वालादित्य बदने उग्रग्रस उग्रग्रस विजृम्भय विजृम्भय घोषय घोषय मारय मारय हन हन गां गीं गूं गैं गौं गः ॐ फट् स्वाहा। ॐ श्रीं ह्रीं क्लीं ऐं श्रीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वसमानाय ठः ठः। ॐ गं गणपतये नमः। नमो महागणपतये पीतवर्णाय दक्षिणशुण्डयुक्ताय वामाङ्गे शक्तिसहिताय अर्धचन्द्रमुकुटधारणाय रसभुजाय मम जनमाङ्गे स्थितदेवग्रह योनिग्रह योगनिग्रह दैत्यग्रह दानव बरसण ग्रह राक्षस ग्रह ब्रह्म राक्षस ग्रह सिद्ध ग्रह यक्ष कुरु ग्रह विद्याधर ग्रह किन्नर ग्रह गंधर्व ग्रह अप्सरा ग्रह भूत ग्रह पिशाच ग्रह कुसमांड ग्रह गजादि ग्रह पूतना ग्रह बाल ग्रह सूर्यादि नव ग्रह मुदगल ग्रह पितृ ग्रह बेताल ग्रह शत्रु ग्रह राजय ग्रह चौर वैरि ग्रह नेत्री ग्रह देवता ग्रह आदि ग्रह व्याधि ग्रह अपस्मरादि ग्रह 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 पुर ग्रह उरग ग्रह सरज ग्रह उक्त ग्रह डामर ग्रह उदक ग्रह अग्नि ग्रह आकाश ग्रह भू ग्रह वायु ग्रह शाली ग्रह धान्यादि ग्रह विषय ग्रह ग्रहानाति ग्रह घोर ग्रह छाया ग्रह सर्प ग्रह विष जीव ग्रह वृश्चिक ग्रह काल ग्रह शाल्य ग्रहादि सर्वान् ग्रहान् नाशय नाशय कालाग्निरुद्र स्वरूपेण दह दह अनुनय अनुनय शोषय शोषय मुखय मुखय कंपय कंपय भक्षय भक्षय निमीलय निमीलय मरदय मरदय विद्रावय विद्रावय निधन निधन स्तंभय स्तंभय उच्चाटय उच्चाटय उष्टन्धय उष्टन्धय मारय मारय चण्ड चण्ड प्रचण्ड प्रचण्ड क्रोध क्रोध ज्वल ज्वल प्रज्वल प्रज्वल ज्वालादित्य बदरे उग्रग्रस उग्रग्रस विजिम्भय विजिम्भय घोषय घोषय मारय मारय हन हन गां गीं गूं गैं गौं गः हुं फट् स्वाहा। ॐ श्रीं ह्रीं क्लीं ऐं श्रीं ग्लौं गङ्गणपतये वरवरद सर्वजनन्मे वसमानय ठः ठः। ॐ गङ्गणपतये नमः। ॐ नमो महागणपतये पीतवर्णाय दक्षिणशुण्डयुक्ताय वामाङ्गे शक्तिसहिताय अर्धचन्द्रमुकुटधारणाय रसभुजाय मम जनमाङ्गे स्थितदेवग्रह योनिग्रह योगनिग्रह दैत्यग्रह दानव बरसण ग्रह। राक्षस ग्रह ब्रह्म राक्षस ग्रह सिद्ध ग्रह यक्ष कुरु ग्रह विद्याधर ग्रह किन्नर ग्रह गंधर्व ग्रह अप्सरा ग्रह भूत ग्रह पिशाच ग्रह कूष्मांड ग्रह गजादि ग्रह भूतना ग्रह बाल ग्रह सूर्यादि नव ग्रह मुदगल ग्रह पितृग्रह वेताल ग्रह शत्रु ग्रह राजय ग्रह चौर बैरी ग्रह नेत्री ग्रह देवता ग्रह आदि ग्रह व्याधि ग्रह अपस्मरादि ग्रह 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 पुर ग्रह पुरग ग्रह सरज ग्रह गुप्त ग्रह डामर ग्रह उदक ग्रह अग्नि ग्रह आकाश ग्रह भूग्रह वायु ग्रह शारि ग्रह धान्यादि ग्रह विषय ग्रह ग्रहणादि ग्रह घोर ग्रह छाया ग्रह सर्प ग्रह विष जीव ग्रह वृश्चिक ग्रह काल ग्रह शाल ग्रहादि सर्वान् ग्रहान्नाशय नाशय कालाग्नि रुद्र स्वरूपेण दह दह अनुनय अनुनय शोषय शोषय मुखय मुखय कंपय कंपय भक्षय भक्षय निमीलय निमीलय मरदय मरदय विद्रावय विद्रावय निधन निधन स्तंभय स्तंभय उच्चाटय उच्चाटय उष्टन्धय उष्टन्धय मारय मारय चंड चंड प्रचंड प्रचंड क्रोध क्रोध ज्वल ज्वल प्रज्वल प्रज्वल ज्वालादित्य बदने उग्रग्रस उग्रग्रस विजृंभय विजृंभय घोषय घोषय मारय मारय हन हन गां गीं गूं गैं गौं गः ॐ फट स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं श्रीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वसमानाय ठः ठः ॐ गं गणपतये नमः। नमो महागणपतये पीतवर्णाय दक्षिणशुण्डयुक्ताय वामाङ्गे शक्तिसहिताय अर्धचन्द्रमुकुटधारणाय दशभुजाय मम जनमाङ्गे स्थितदेव ग्रह योनिग्रह योगनिग्रह दैत्य ग्रह दानव बरसन ग्रह राक्षस ग्रह ब्रह्म राक्षस ग्रह सिद्ध ग्रह यक्ष कुरु ग्रह विद्याधर ग्रह किन्नर ग्रह गंधर्व ग्रह अप्सरा ग्रह भूत ग्रह पिशाच ग्रह कुसमांड ग्रह गजादि ग्रह पूतना ग्रह बाल ग्रह सूर्यादि नव ग्रह मुदगल ग्रह पितृ ग्रह बेताल ग्रह शत्रु ग्रह राजय ग्रह चौर वैरि ग्रह नेत्री ग्रह देवता ग्रह आदि ग्रह व्याधि ग्रह अपस्मरादि ग्रह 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 पुर ग्रह उरग ग्रह सरज ग्रह उक्त ग्रह डामर ग्रह उदक ग्रह अग्नि ग्रह आकाश ग्रह भू ग्रह वायु ग्रह शाली ग्रह धान्यादि ग्रह विषय ग्रह ग्रहानाति ग्रह घोर ग्रह छाया ग्रह सर्प ग्रह विष जीव ग्रह वृश्चिक ग्रह काल ग्रह शाल्य ग्रहादि सर्वान् ग्रहान् नाशय नाशय कालाग्निरुद्र स्वरूपेण दह दह अनुनय अनुनय शोषय शोषय मुखय मुखय कंपय कंपय भक्षय भक्षय निमीलय निमीलय मरदय मरदय विद्रावय विद्रावय निधन निधन स्तंभय स्तंभय उच्चाटय उच्चाटय उष्टन्धय उष्टन्धय मारय मारय चंड चंड प्रचंड प्रचंड क्रोध क्रोध ज्वल ज्वल प्रज्वल प्रज्वल ज्वालादित्य बदरे उग्रग्रस उग्रग्रस विजिंभय विजिंभय घोषय घोषय मारय मारय हन हन गां गीं गूं गैं गौं गः हुं फट स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं श्रीं ग्लौं गं गणपतये वरवरद सर्वजनन्मे वसमानय ठः ठः ॐ गं गणपतये नमः। ॐ नमो महागणपतये पीतवर्णाय दक्षिणशुण्डयुक्ताय वामाङ्गे शक्तिसहिताय अर्धचन्द्रमुकुटधारणाय दशभुजाय मम जनमाङ्गे स्थितदेव ग्रह योनिग्रह योगनिग्रह दैत्य ग्रह दानव बरसन ग्रह राक्षस ग्रह ब्रह्म राक्षस ग्रह सिद्ध ग्रह यक्ष कुरु ग्रह विद्याधर ग्रह किन्नर ग्रह गंधर्व ग्रह अप्सरा ग्रह भूत ग्रह पिशाच ग्रह कूष्मांड ग्रह गजादि ग्रह भूतना ग्रह बाल ग्रह सूर्यादि नव ग्रह मुदगल ग्रह पितृग्रह वेताल ग्रह शत्रु ग्रह राजय ग्रह चौर बैरी ग्रह नेत्री ग्रह देवता ग्रह आदि ग्रह व्याधि ग्रह अपस्मरादि ग्रह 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 पुर ग्रह उरग ग्रह सरज ग्रह उक्त ग्रह डामर ग्रह उदक ग्रह अग्नि ग्रह आकाश ग्रह भूग्रह वायु ग्रह शारि ग्रह धान्यादि ग्रह विषय ग्रह ग्रहणादि ग्रह घोर ग्रह छाया ग्रह सर्प ग्रह विष जीव ग्रह वृश्चिक ग्रह काल ग्रह शाल ग्रहादि सर्वान् ग्रहान् नाशय नाशय कालाग्निरुद्र स्वरूपेण दह दह अनुनय अनुनय शोषय शोषय मुखय मुखय कंपय कंपय भक्षय भक्षय निमीलय निमीलय मरदय मरदय विद्रावय विद्रावय निधन निधन स्तंभय स्तंभय उच्चाटय उच्चाटय उष्टन्धय उष्टन्धय। बन्धय मारय मारय चण्ड चण्ड प्रचण्ड प्रचण्ड क्रोध क्रोध ज्वल ज्वल प्रज्वल प्रज्वल ज्वालादित्य बदने उग्रग्रस उग्रग्रस विजृम्भय विजृम्भय घोषय घोषय मारय मारय हन हन गां गीं गूं गैं गौं गः ॐ फट स्वाहा। ॐ श्रीं ह्रीं क्लीं ऐं श्रीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वसमानाय ठः ठः। ॐ गं गणपतये नमः। नमो महागणपतये पीतवर्णाय दक्षिणशुण्डयुक्ताय वामाङ्गे शक्तिसहिताय अर्धचन्द्रमुकुटधारणाय दशभुजाय मम जनमाङ्गे स्थितदेवग्रह योनिग्रह योगनिग्रह दैत्यग्रह दानव बरसन ग्रह राक्षस ग्रह ब्रह्म राक्षस ग्रह सिद्ध ग्रह यक्ष कुरु ग्रह विद्याधर ग्रह किन्नर ग्रह गंधर्व ग्रह अप्सरा ग्रह भूत ग्रह पिशाच ग्रह कुसमांड ग्रह गजादि ग्रह पूतना ग्रह बाल ग्रह सूर्यादि नव ग्रह मुदगल ग्रह पितृ ग्रह बेताल ग्रह शत्रु ग्रह राजय ग्रह चौर वैरि ग्रह नेत्री ग्रह देवता ग्रह आदि ग्रह व्याधि ग्रह अपस्मरादि ग्रह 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 पुर ग्रह उरग ग्रह सरज ग्रह उक्त ग्रह डामर ग्रह उदक ग्रह अग्नि ग्रह आकाश ग्रह भू ग्रह वायु ग्रह शाली ग्रह धान्यादि ग्रह विषय ग्रह ग्रहानाति ग्रह घोर ग्रह छाया ग्रह सर्प ग्रह विष जीव ग्रह वृश्चिक ग्रह काल ग्रह शाल्य ग्रहादि सर्वान् ग्रहान् नाशय नाशय कालाग्निरुद्र स्वरूपेण दह दह अनुनय अनुनय शोषय शोषय मुखय मुखय कंपय कंपय भक्षय भक्षय निमीलय निमीलय मरदय मरदय विद्रावय विद्रावय निधन निधन स्तंभय स्तंभय उच्चाटय उच्चाटय उष्टन्धय उष्टन्धय मारय मारय चण्ड चण्ड प्रचण्ड प्रचण्ड क्रोध क्रोध ज्वल ज्वल प्रज्वल प्रज्वल ज्वालादित्य बदरे उग्रग्रस उग्रग्रस विजिम्भय विजिम्भय घोषय घोषय मारय मारय हन हन गां गीं गूं गैं गौं गः हुं फट् स्वाहा। ॐ श्रीं ह्रीं क्लीं ऐं श्रीं ग्लौं गं गणपतये वरवरद सर्वजनन्मे वसमानय ठः ठः। ॐ गं गणपतये नमः। ॐ नमो महागणपतये पीतवर्णाय दक्षिणशुण्डयुक्ताय वामाङ्गे शक्तिसहिताय अर्धचन्द्रमुकुटधारणाय दशभुजाय मम जनमाङ्गे स्थितदेवग्रह योनिग्रह योगनिग्रह दैत्यग्रह दानव बरसन ग्रह राक्षस ग्रह ब्रह्म राक्षस ग्रह सिद्ध ग्रह यक्ष कुरु ग्रह विद्याधर ग्रह किन्नर ग्रह गंधर्व ग्रह अप्सरा ग्रह भूत ग्रह पिशाच ग्रह कूष्मांड ग्रह गजादि ग्रह पूतना ग्रह बाल ग्रह सूर्यादि नव ग्रह मुदगल ग्रह पितृग्रह बेताल ग्रह शत्रु ग्रह राजय ग्रह चौर वैरि ग्रह नेत्री ग्रह देवता ग्रह आदि ग्रह व्याधि ग्रह अपस्मरादि ग्रह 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 पुर ग्रह उरग ग्रह सरज ग्रह उक्त ग्रह डामर ग्रह उदक ग्रह अग्नि ग्रह आकाश ग्रह भूग्रह वायु ग्रह शारि ग्रह धान्यादि ग्रह विषय ग्रह ग्रहणादि ग्रह घोर ग्रह छाया ग्रह सर्प ग्रह विष जीव ग्रह वृश्चिक ग्रह काल ग्रह शाल ग्रहादि सर्वान् ग्रहान् नाशय नाशय कालाग्निरुद्र स्वरूपेण दह दह अनुनय अनुनय शोषय शोषय मुखय मुखय कंपय कंपय भक्षय भक्षय निमीलय निमीलय मरदय मरदय विद्रावय विद्रावय निधन निधन स्तंभय स्तंभय उच्चाटय उच्चाटय उष्टन्धय उष्टन्धय मारय मारय चण्ड चण्ड प्रचण्ड प्रचण्ड क्रोध क्रोध ज्वल ज्वल प्रज्वल प्रज्वल ज्वालादित्य बदने उग्रग्रस उग्रग्रस विजृम्भय विजृम्भय घोषय घोषय मारय मारय हन हन गां गीं गूं गैं गौं गः ॐ फट् स्वाहा। ॐ श्रीं ह्रीं क्लीं ऐं श्रीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वसमानाय ठः ठः। ॐ गं गणपतये नमः। नमो महागणपतये पीतवर्णाय दक्षिणशुण्डयुक्ताय वामाङ्गे शक्तिसहिताय अर्धचन्द्रमुकुटधारणाय दशभुजाय मम जनमाङ्गे स्थितदेवग्रह योनिग्रह योगनिग्रह दैत्यग्रह दानव बरसन ग्रह राक्षस ग्रह ब्रह्म राक्षस ग्रह सिद्ध ग्रह यक्ष कुरु ग्रह विद्याधर ग्रह किन्नर ग्रह गंधर्व ग्रह अप्सरा ग्रह भूत ग्रह पिशाच। ग्रह कुसमांड ग्रह गजादि ग्रह पूतना ग्रह बाल ग्रह सूर्यादि नवग्रह मुदगल ग्रह पितृ ग्रह बेताल ग्रह शत्रु ग्रह राजय ग्रह चौर वैरि ग्रह नेत्री ग्रह देवता ग्रह आदि ग्रह व्याधि ग्रह अपस्मरादि ग्रह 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 पुर ग्रह उरग ग्रह सरज ग्रह उक्त ग्रह डामर ग्रह उदक ग्रह अग्नि ग्रह आकाश ग्रह भू ग्रह वायु ग्रह शाली ग्रह धान्यादि ग्रह विषय ग्रह ग्रहानाति ग्रह घोर ग्रह छाया ग्रह सर्प ग्रह विष जीव ग्रह वृश्चिक ग्रह काल ग्रह शाल्य ग्रहादि सर्वान् ग्रहान् नाशय नाशय कालाग्निरुद्र स्वरूपेण दह दह अनुनय अनुनय शोषय शोषय मुखय मुखय कंपय कंपय भक्षय भक्षय निमीलय निमीलय मरदय मरदय विद्रावय विद्रावय निधन निधन स्तंभय स्तंभय उच्चाटय उच्चाटय उष्टन्धय उष्टन्धय मारय मारय चंड चंड प्रचंड प्रचंड क्रोध क्रोध ज्वल ज्वल प्रज्वल प्रज्वल ज्वालादित्य बदरे उग्रग्रस उग्रग्रस विजिम्भय विजिम्भय घोषय घोषय मारय मारय हन हन गां गीं गूं गैं गौं गः हुं फट् स्वाहा। ॐ श्रीं ह्रीं क्लीं ऐं श्रीं ग्लौं गङ्गणपतये वरवरद सर्वजनन्मे वसमानय ठः ठः। ॐ गङ्गणपतये नमः। ॐ नमो महागणपतये पीतवर्णाय दक्षिणशुण्डयुक्ताय वामाङ्गे शक्तिसहिताय अर्धचन्द्रमुकुटधारणाय दशभुजाय मम जनमाङ्गे स्थितदेव ग्रह योनिग्रह योगनिग्रह दैत्य ग्रह दानव बर्षण ग्रह राक्षस ग्रह ब्रह्म राक्षस ग्रह सिद्ध ग्रह यक्ष कुरु ग्रह विद्याधर ग्रह किन्नर ग्रह गंधर्व ग्रह अप्सरा ग्रह भूत ग्रह पिशाच ग्रह कूष्मांड ग्रह गजादि ग्रह भूतना ग्रह बाल ग्रह सूर्यादि नव ग्रह मुदगल ग्रह पितृग्रह बेताल ग्रह शत्रु ग्रह राजय ग्रह चौर वैरि ग्रह नेत्री ग्रह देवता ग्रह आदि ग्रह व्याधि ग्रह अपस्मरादि ग्रह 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 पुर ग्रह उरग ग्रह सरज ग्रह उक्त ग्रह डामर ग्रह उदक ग्रह अग्नि ग्रह आकाश ग्रह भूग्रह वायु ग्रह शालि ग्रह धान्यादि ग्रह विषय ग्रह ग्रहणादि ग्रह घोर ग्रह छाया ग्रह सर्प ग्रह विष जीव ग्रह वृश्चिक ग्रह काल ग्रह शाल ग्रहादि सर्वान् ग्रहान् नाशय नाशय कालाग्निरुद्र स्वरूपेण दह दह अनुनय अनुनय शोषय शोषय मुखय मुखय कंपय कंपय भक्षय भक्षय निमीलय निमीलय मरदय मरदय विद्रावय विद्रावय निधन निधन स्तंभय स्तंभय उच्चाटय उच्चाटय उष्टन्धय उष्टन्धय मारय मारय चंड चंड प्रचंड प्रचंड क्रोध क्रोध ज्वल ज्वल प्रज्वल प्रज्वल ज्वालादित्य बदने उग्रग्रस उग्रग्रस विजृंभय विजृंभय घोषय घोषय मारय मारय हन हन गां गीं गूं गैं गौं गः ॐ फट् स्वाहा। ॐ श्रीं ह्रीं क्लीं ऐं श्रीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वसमानाय ठः ठः। ॐ गं गणपतये नमः।